आदरणीयाः पूज्याः गुरवः प्रियश्छात्राः अतिथिगणाः सर्वेभ्यः मम सादरणं नमस्कारः। मम नाम रघुवीर शर्मा। सर्वेभ्यः स्वातन्त्र्यदिवसस्य हार्दिकशुभकामनाः। अद्य अस्माकं कृते अत्यन्तं गौरवस्य दिवसः अस्ति। अद्य वयं तस्य महान् राष्ट्रस्य उत्सवं मन्यामहे, यस्य नाम भारतवर्षम् इति। भारतं केवलं देशस्य नाम नास्ति। भारतम् एकः भावः अस्ति, सभ्यता अस्ति, संस्कृतिः अस्ति, संस्कारः अस्ति, अस्माकं गौरवम् अस्ति। अस्माकं देशस्य प्राचीनपरम्परा वदति, माता भूमिः पुत्रोऽहं पृथिव्याः। भूमिः अस्माकं माता अस्ति, वयं तस्याः पुत्राः स्मः। अतः भारतभूमिः अस्माकं कृते केवलं मृत्तिका नास्ति, सा अस्माकं जननी अस्ति। प्रियाः बान्धवाः, अद्य वयं स्वातन्त्र्याः स्मः। स्वेच्छया वदामः, स्वेच्छया शिक्षां प्राप्नुमः, स्वेच्छया स्वजीवनस्य निर्णयं कुर्मः। किन्तु एतत् स्वातन्त्र्यम् अस्मान् सहजतया न प्राप्तम्। अस्य स्वातन्त्र्यस्य पृष्ठे असङ्ख्यवीराणां रक्तं, त्यागं, तपस्या, संघर्षश्च अस्ति। कश्चित् वीरः कारागारे यातनाम् असहत, कश्चित् वीरः स्वजीवनं राष्ट्राय समर्पितवान्, कश्चित् वीरः हसन् हसन् मृत्युम् आलिङ्गितवान्। तेषां सर्वे एकमेव स्वप्नम् आसीत्, भारतं स्वातन्त्र्यं भवतु। अतः अस्माभिः कदापि स्वातन्त्र्य मूल्यं न विस्मर्तव्यम्। अब भारत स्वतंत्रता संग्रामे अनेक वीराः स्वजीवनं समर्पितवान्। भगत सिंहः युवावस्थायामेव स्वजीवनं समर्पितवान्। चन्द्रशेखर आजादः प्रतिज्ञां कृतवान्, यत्सः कदापि शत्रोः हस्ते जीवितः न गमिष्यति। रानी लक्ष्मीबाई अद्भुतं शौर्यं प्रदर्श्य भारत इतिहासे स्वनाम सुवर्णाक्षरैः लिखितवती। सुभाष चंद्र बोसः भारतीयान् आह्वयत्, तुम मुझे खून दो, मैं तुम्हें आज़ादी दूंगा। एते सर्वे वीराः अस्मान् शिक्षयन्ति यत् शिक्षयन्ति। राष्ट्रस्य हिताय स्वार्थस्य त्यागः एव देशभक्तिः। अद्य अस्मिन् पवित्रे दिवसे वयं सर्वे संकल्पं कुर्मः, न वयं राष्ट्रस्य अपमानं करिष्यामः, न वयं प्रकृतेः विनाशं करिष्यामः, न वयं परस्परं द्वेषं करिष्यामः, न वयं असत्यमार्गं न गमिष्यामः। जय हिंद, भारत माता की जय।